श्री परमात्मने नमः। अथ श्री विष्णु सहस्रनाम स्तोत्रम्। यस्य स्मरणमात्रेण जन्म संसार बन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रविष्णवे नमः। समस्तभूतानां मादिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रविष्णवे। वैशम्पायनुवाच श्रुत्वा धर्मान् शेषेण पावनानि च सर्वशः युधिष्ठिरः शान्तनवं पुनरेवाभ्यभाषत। युधिष्ठिरुवाच किमेकं दैवतं लोके किं वाप्येकं परायणं स्तुवन्ताकं कमर्चन्तः प्राप्नुयुर्मानवाः शुभम्। को धर्मः सर्वधर्माणां भवतः परमो मतः किं जपन्मुच्यते जन्तुर्जन्म संसारबन्धनात्। भीष्म उवाच विष्णोर्नाम सहस्रं मे शृणु पापभयापहम्। यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये। ॐ विश्वं विष्णुर्वषट्कारो भूतभव्यभवत्प्रभुः भूतकृत् भूतभृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमा गतिः। अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदां नेता प्रधानपुरुषेश्वरः। नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः सर्वः सर्वाशिवस्थाणुर्भूतानिधिरिव्ययः। सम्भवो भावनो भर्ता प्रभवः प्रभुरीश्वरः स्वयंभू शम्भुरादित्या पुषराक्षो महास्वनः। अनाधिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो हृषीकेशः पद्मनाभोऽमरप्रभुः। विश्वकर्मा मनुस्त्वष्टास्तविष्टः स्तविरुध्रुवः अग्राह्य शाश्वतः कृष्णो लोहिताक्षा प्रदर्दनः। प्रभूतस्त्रिक्कबुद्धामा पवित्रं मङ्गलं परम्। ईशानः प्राणदः प्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः। हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः। ईश्वरो विक्रमी धन्वी मेधावी विक्रमः क्रमः। अनुत्तमो दुराधर्षः कृतज्ञः कृतिरात्मवान्। सुरेशः शरणं शर्म विश्वरेता प्रजाभवः। अहत् संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः। अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वादरुच्युता। वृषा कविरमेयात्मा सर्वयोगविनिश्रितः। वसुर्वसुमनः सत्यः समात्मा संमितः समः। अमोघः पुण्डरीकाक्षो विश्वकर्मा विशाकृतिः। रुद्रो बहुशिरा वहपुर्विश्वयोनिः शुचिस्रवाः। अमृतः शाश्वतस्थाणुर्वरारोहो महातपा। स्वर्गः सर्वविद्भानुर्विचक्षेणो जनार्दनः। वेदो विद्विद्व्यङ्गो वेदाङ्गो विद्वित्कविः। लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षः कृताकृतः। चतुरात्मा चतुर्व्यूहश्चतुर्दृष्टा चतुर्भुजः। प्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः। अनघो वियोजेता विश्वयोनिः पुनर्वसुः। उपेन्द्रो वामनः प्रांशुरमोघा शुचिरुर्जितः। अतीन्द्रः संग्रह सर्गो धृतात्मा नेमो यमः। वेद्यो वैद्य सदा योगी वीरः माधवो मधुः। अतीन्द्रियो महामायो महोत्साहो महाबलः। महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः। अनिदेशवपुः श्रीमान् मे आत्मा महादधृक्। महेश्वासो महीभर्ता श्रीनिवासः सतां गतिः। अनिरुद्धासुरानन्दो गोविन्दो गोविदाम्पतिः। मरीचिर्दमनो हंसः सुवर्णो भुजगोत्तमः। हिरण्यनाभः सुतपा पद्मनाभः प्रजापतिः। अमृतुः सर्वदिक्सिंहः सन्धाता सन्धिमा स्थिरः। अजो दुर्मर्षणः शास्ता विशुद्धात्मा सुरार्यः।
गुरुर्गुरुत्तमो धाम सत्यः सत्यपराक्रमः निमिषो निमिषसहस्रग्भि वाचस्पतिरदार्धी अग्रणिर्ग्रामणिः श्रीमान् न्यायो नेता समीरणः सहस्रमूर्ता विश्वात्मा सहस्राक्षः सहस्रपात् आवर्तनो निवृत्तात्मा संवृतः संप्रमर्दनः अह संवर्तको वह्निररिणो धरणीधरः प्रसादा प्रसन्नात्मा विश्वधिक् विश्वभिक् विभुः सत्कर्ता सत्कृतः साधुर्जह्नुर्नारायणो नरः असंख्येयो प्रमेयात्मा विशिष्टाशेषकिच्छुषिः सिद्धार्थः सिद्धिसंकल्पः सिद्धिदः सिद्धिसाधनः वृषाहि वृषभो विष्णुर्विश्वपर्वा विशूदरः वर्धनो वर्धमानस्य विविक्तः श्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदु वसुः नैकरूपो विहद्रूपा सविभिष्टा प्रकाशनः ओजस्तेजो धुतिधरः प्रकाशात्मा प्रतापनः ऋद्धः स्पष्टाक्षरो मन्त्रश्चन्द्रांशुभास्करद्युतिः अमृता सुद्भवो भानुः ससबिन्दुः सुरेश्वरः औषधं जगतः सेतुः सत्यधर्मा पराक्रमः भूतभव्यभवन्नाथः पवनः पावनो नलः कामः कामकृत्कान्तः कामः कामप्रदः प्रभुः युगादिकृयुगावर्तो नेकमायु महासनः अदृश्यो व्यक्तरूपस्य सहस्रजितनन्तजित् इष्टो विशिष्टः शिष्टेष्टः स्कन्दी नहसो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युतः प्रथितः प्राण प्राणदो वासुवानुजः अपां निधिनिधिष्ठाता प्रमत्तः प्रतिष्ठितः स्कन्दः स्कन्दधरो दुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुरादिदेवो पुरन्दरः अशोकस्तारणस्तारः शूरः सौरिर्जनेश्वरः अनुकूला सतावर्तः पद्मी पद्मनिभीक्षणः पद्मनाभोरविन्दाक्षः पद्मगर्भः शरीरभृत् महर्धिरिद्धो वृद्धात्मा महाक्षो गरुडध्वज अतुलः सर्वो भीमः समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः विक्षरो रोहितुर्मार्गो हेतुर्दामोदरः सः महीधरो महाभागो वेगवान् मितासनः उद्भवः शोभणा देवा श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहा व्यवस्यायो व्यवस्थाना संस्थानदः स्थानदो ध्रुवा परद्धि परमस्पष्टा स्पुष्टा पुष्टा सुभीक्षणा रामो विरामो विरजो मार्गो नेयो नयो नयः वीरः सत्यमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राण प्राणदः प्रणवः पृथुः हिरण्यगर्भः शत्रुघ्नो वाप्तो वायुरथोक्षजः ऋतुः सुदर्शनः कालः परमेष्टि परिग्रहः उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारः स्थावरस्ताणुः प्रमाणं बीजमव्ययम् अर्थो नर्थो महाकोशो महाभोगो महाधनः अनिर्विष्णः स विष्णु भूर्धर्मयुपो महानखः नक्षत्रनेमिर्नक्षत्रे समः सामः समीहनः यज्ञयज्ञो महेजस्य क्रतुः सत्रां सतां गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमं सुब्रतः सुमुखः सूक्ष्मा सुघोषो सुखदा सुहृत् मनोहरो यद्क्रोधो वीरबाहुर्विदारणः स्वापनः स्वापसो वापे नैकात्मा नैककर्मकृत् वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वर धर्मगुप्त धर्मकृद्धर्मे सदसदक्षरमरैव च सदसरक्षरमक्षरम् अभिज्ञाता सहस्रांशुर्विदाता कृतलक्षणः गभस्तनेमिः शस्वस्था सिंहो भूतमहेश्वर आदिदेवो महादेवो देवेशो देवीभृद्गुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः
शरीरभूतभृद्भोक्ता कवीन्द्रो भूरिदक्षिणः सोमपोमृतपः सोमः पुरजित्पुरुषोत्तमः विनियोजयः सत्यसन्धो दासारः शाश्वतां पतिः जीवो विनियता साक्षी मुकुन्दो मितविक्रमः अम्भो निन्धीनरन्तात्मा महोदधिशयोऽन्तकः अजो महारा स्वाभाव्यो जितामित्र प्रमूर्धनः आनन्दो नन्दनो नन्दा सत्यधर्मा त्रिविक्रमः महर्षि कपिलाचार्यः कृतज्ञो मेदनीपतिः त्रिपदस्त्रिदशाध्यक्षो महाशृङ्गः कृतानकृत् महावराहो गोविन्दः सुषेणः कनकाङ्गदी गुह्यो गभीरो गहनो गुप्तश्चक्रगदाधरः वेद्यास्वाङ्गो जितः कृष्णो दृढः सङ्कर्षणोच्युतः वर्णो वारणो वृक्षः वृषराक्षो महामनः भगवान् भगहानन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्या सहस्रेण गतिसत्तमः सुन्धवाखण्डपरशुर्दारिणो तरुणप्रदः दिवस्पृक् सर्वविज्ञासो वाचस्पतिर्यो निजः त्रिसामा सामगः सामा निर्वाणां भेषसां विशाख संन्यासकृच्छमः शान्तो निष्ठा शान्तिः परायणां शुभांगा शान्तिदः सृष्टा कुमुदः कुवलीशयः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिवर्ति निवृत्तात्मा संसेता सेनकिच्छिवः श्रीवत्सवक्षाः श्रीवासः श्रीपतिः श्रीमताम्बरः श्रीदः श्रीशः श्रीनिवासः श्रीनिधिः श्रीविभावनः श्रीधरः श्रीकरः श्रेयः श्रीमालोकत्रयाश्रयः स्वक्षः स्वज्ञा सदानन्दो नन्दिर्ज्योतिर्गणेश्वर विजेतात्मा विधेयात्मा सदकृति छिन्न संशयः उदीर्णः सर्वचक्षुरनीशा शाश्वतस्थिरः भूषयो भूषणो भूतिर्भुशोको शोकनाशनः अर्चिस्मार्चितः कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रथिरता प्रद्युम्नो मितिविक्रमः कालनेमी निहावीरः सौरिः सूर्यजनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवा केशया हरिः कामदेवा कामपाला कामी कान्ताकृतागमः अनिदेशवपुर्विष्णुर्वीरो नन्तो धनञ्जयः ब्रह्मण्यो ब्रह्मकृद्ब्रह्मा ब्रह्म ब्रह्मविवर्धनः ब्रह्मविद् ब्राह्मणो ब्रह्मे ब्रह्मज्ञो ब्राह्मणप्रियः महाकर्मो महाकर्मा महातेजा महोरगः महाक्रतुर्महायज्वा महायज्ञो महाहविः स्तव्यः स्तवप्रियः स्तोत्रां स्तुतिः स्तोतारणप्रियः पूर्णः पूर्यता पुण्यः पुण्यकृतिरनामयः मनोजवस्तीर्थकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेव वसुर्वसुमना हविः सद्गतिः सत्कृतिः सत्ता सद्भूतिः सत्परायणः सूरसेनो यदुश्रेष्ठः सन्निवासा सुयामुनः भूतावासो वासुदेवः सर्वासु निलयो नलः गर्भः गर्भतो दृप्तो दुर्धरोऽथापराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिर्मूर्तिमान् अनेकमूर्तिरप्यक्तः शतमूर्तिः शताननः एको नैकः स्तवः कः किं यत्तद्वदवनुत्तमं लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गचन्दनाङ्गदी वीरः विषमः शून्यो धृताशीरश्चलश्चलः अमानी मानदो मान्यो लोकस्वामी त्रिलोकधृत् सुमेधा मेधजो धन्या सप्तमेधाधराधरः तेजो वृषो धृतिधरा सर्वशस्त्रभिताम्बरः व्यग्रहो न्यग्रहो व्यग्रो नैकशृङ्गो गदाग्रजः चतुर्मूर्तिश्चतुर्बाहुश्चतुर्व्यूहुश्चतुर्गतिः चतुरात्मा चतुर्भावश्चतुर्वेदिविदेकपात् समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरार्यः शुभांगो लोकसारंगः सुतन्तुस्तन्तुवर्धनः इंद्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुन्दरः सुन्दो रत्ननाभः सुलोचनः
अर्घोवादसनः श्रृंगे जयन्ती सर्वविजयी सुवर्णबिंदु रक्षोभ्य सर्वभागेश्वरेश्वरः महाहृदो महागर्तो महाभूतो महानिधिः कुमुदः कुन्दरः कुन्दा प्रजन्यः पावनो नीलः अमृतासु मृतवपुः सर्वज्ञः सर्वतोमुखः सुलभः सुप्रतः सिद्धः शत्रुषि शत्रुतापनः ग्रोधोदुम्बरो स्वस्चारुणानिसूदना सहस्रार्थे सप्तजिह्वा सप्तधा सप्तवाहना अमूर्तिरनघोचिन्तो भयकृत भयनाशना अरुण बृहत्कृशा स्थूलो गुणभृन्निगणो महान् अधृता स्वधृता स्वास्यः प्राङ्गवंशो वंशवर्धना भारभृत्कथितो योगे योगी सा सर्वकामदः आश्रमः श्रवणः सामा सुवर्णो वायुवाहना धनुर्धनो धनुर्वेदो दण्डो दमिता दमः अपराजिता सर्वसहो नियन्ता नेमो यमः सत्तवान् सात्विकः सत्या सत्यधर्मपरायणः अभिप्रियायः प्रियार्हुरः प्रियकृत प्रीतिवर्धना विहाय सद्गति ज्योतिः सुरुचिर्हुद्विग्विभु रविर्विरोचना सूर्या सविता रविलोचना अनंतो हुद्भोक्ता सुगतो नैगजोग्रजः अनिर्विष्णा सदा वर्षे लोकधिष्ठानमद्भुतः सनात् सनात्तमनः कपिला कविरप्ययः स्वस्थिदः स्वस्थकृत् स्वस्ति स्वस्ति भुक् स्वस्ति दक्षिणः रौद्रः कुण्डली चक्रे विक्रमयूर्जित शासनः सप्तातिका सप्तशः शिशिरः सर्वरीकरः अक्रूरः पेशलो दक्षो दक्षिणः समिताम्बरः वितत्तमो वीतभया पुण्यश्रवणकीर्तनः उत्तारणो दुष्कृतः पुण्यो दुःस्वप्ननाशनः वीरः रक्षणः सन्तु जीवनः परिवस्थिता अनन्तरूपो अनन्तश्रीर्जिद्मन्युर्भयापः चतुरस्रो गभीरात्मा विदिशो व्यादिशो दिशः अनादिर्भूर्भुवो लक्ष्मीः सुवीरो रुचिराङ्गदः जननो जनजनमादिर्भीमो भीमपराक्रमः आधारनिलयो धाता पुष्पहासा प्रजाकरः ऊर्ध्वः सत्पथाचारः प्राणदः प्रणवः प्रणः प्रमाणं प्राणनिलयः प्राणभृत् प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्ममृत्युजरातिगः भूर्भुवः स्वस्तरुस्तारा सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्ग्यो यज्ञवाहना यज्ञभृद्यज्ञकृद्यज्ञी यज्ञभुग्यज्ञसाधना यज्ञान्धकृद्यज्ञयगुह्या मन्वन्नाद एव च आत्मयोनि स्वयं जातो वैखानः सामगायनः देवकी नंदनः सृष्टा सिद्धीसः पापनाशना संगभृन्दकी चक्रे सारंगधनवा गदाधरा रथांगपाणि रक्षोभ्य सरप्रहणायुधा सरप्रहणायुधा ॐ नमः इतीदं कीर्तनीयस्य केशवस्य महात्मना नाम्नां सहस्रं दिव्यानामशेषेण प्रकीर्तिताम् यैदं शृणुया नित्यं यश्चापि प्रकीर्तयेत् नाशुभं प्राप्नुयात् किञ्चित् सोमुन्निः च मानवः वेदांगो ब्राह्मणः स्यात् क्षत्रियो विजयी भवेत् वैश्यो धन समृद्ध्या सात् शूद्रा सुखमो आप्नुयात् धर्मार्थी प्राप्नुयात् धर्म अर्थार्थी चात्रमो आप्नुयात् कामान्मो आप्नुयात् कामी प्रजार्थी प्राप्नुयात् प्रजाम् भक्तिमान्यः सदोत्थाय श्रुतिस्तद्गतमानसः सहस्रं वासुदेवस्य नाम्नामेतत् प्रकीर्तयेत् यशः प्राप्नोति विपुलं ज्ञातिप्राध्यानमेव च अचलां श्रियं वाप्नोति श्रेयः प्राप्नोति मनुत्तमं न भयं क्वचिदाप्नोति वीर्यं तेजस्य विन्दति भवत्यरोगो द्युतिमान् बलरूपगुणान्वितः रोगार्तो मुच्यते रोगात् बद्धो मुच्येत् बन्धनात् भयान्मुच्येत् भीतस्तु मुच्येतापन्न आपदः दुर्गाणनिरत्यासु पुरुषः पुरुषोत्तमम् स्तुवन्नाम सहस्रेण नित्यं भक्ति समन्वितः वासुदेवाश्रयो मर्त्यो वासुदेवपरायणः सर्वपापविशुद्धात्मा याति ब्रह्म सनातनं न वासुदेव भक्तानां नाशुभं विजते क्वचित् जन्म मृत्यु जरा व्याधि भयं नैवोपजायते
इवं स्तवमधीयान श्रद्धा भक्त समन्वितः युज्येतात्मसुखशान्ति श्रीधृति स्मृति कीर्तिभिः न क्रोधो न च वात्सर्यं न लोभो न शुभामतिः भवन्ति कृतपुण्यानां भक्तानां पुरुषोत्तमे द्यौष चन्द्रार्क नक्षत्राखं दिशो भूर्महोदधिः वासुदेवस्य वीर्येण विवृतानि महात्मनः ससुरासुर गन्धर्वं सैरोकराक्षसं जगदवसेद वर्तेदं कृष्णस्य चराचरम् इन्द्राणि मनोबुद्धि सत्त्वं तेजोबलं धृतिः वासुदेवात्मकन्याहु क्षेत्रज्ञं क्षेत्रज्ञ एव च सर्वागमानमाचार प्रथमं परिकल्पते आचार प्रभो धर्मो धर्मस्य प्रभुरच्युता ऋषयः पितरो देवा महाभूतानि धातवः जंगमा जंगमं चेदं जगन्नारायणोद्भवम् योगो ज्ञानं तथा सांख्यं विद्या शिल्पादिकर्म च वेदाशास्त्राणि विज्ञानमेतत् सर्वं जनार्दनम् एको विष्णुर्महद्भूतं पृथग्भूतानि केकशः स्त्रीलोकव्याप्तभूतात्मा भुङ्क्ते विश्वभुग्व्ययः इवं स्तवं भगवतो विष्णुर्व्यासेन कीर्तितं पठेद्य इच्छेत पुरुषः श्रेयः प्राप्तुं सुखानि च विश्वेश्वरमजं देवं जगतः प्रभराप्ययं भजयन्ते पुषराक्षं न ते यान्ति पराभवम् यस्य स्मरणमात्रेण जन्म संसारबन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रविष्णवे नमः समस्तभूतानां मादिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रविष्णवे वैशम्पायनुवाच श्रुत्वा धर्मान् शेषेण पावनानि च सर्वशः युधिष्ठिरः शान्तनवं पुनरेवाभ्यभाषत युधिष्ठिरुवाच किमेकं दैवतं लोके किं वापेकं परायणं स्तुवन्ताकं कमर्चन्तः प्राप्नुयुर्मानवाः शुभं को धर्मः सर्वधर्माणां भवतः परमो मतः किं जपन्मुच्यते जन्तुर्जन्म संसारबन्धनात् भीष्म उवाच जगत्प्रभुं देवदेवमनन्तं पुरुषोत्तमं स्तुवन्नाम सहस्रेण पुरुषः सततोत्थितः तमेव चारयन् नित्यं भक्ता पुरुषमव्ययं ध्यायन् स्तुवन्नमश्च यजमानस्तमेव च अनादिनिधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षं स्तवन् नित्यं सर्वदुःखातिगो भवेत् ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतभवोद्भवम् एष मे सर्वधर्माणां धर्मोऽधिकतमो मतः यद्भक्त्या पुण्डरीकाक्षं स्तवेत् चेन्नरः सदा परमं यो महत्तेजः परमं यो महत्तपः परमं यो महद्ब्रह्म परमं यः परायणं पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलं दैवतं देवतानां च भूतानां यो व्यः पिता यतः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिंश्च प्रलयं यान्ति पुनरेव युगक्षये तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोर्नाम सहस्रं मे शृणु पापभयापहम् यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये ॐ विश्वं विष्णुर्वषट्कारो भूतभव्यभवत्प्रभुः भूतकृद्भूतभृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमा गतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदां नेता प्रधानपुरुषेश्वरः नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः सर्वः सर्वास्यवस्थाणुर्भूतानिधिरित्ययः सम्भवो भावनो भर्ता प्रभवः प्रभुरीश्वरः स्वयंभू शम्भुरादित्या पुषराक्षो महास्वनः
अनाधिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो हृषीकेशः पद्मनाभोऽमरप्रभुः विश्वकर्मा मनुस्त्वष्टास्तविष्टः स्तविरुध्रुवः अग्राह्य शाश्वतः कृष्णो लोहिताक्षप्रदर्दनः प्रभूतस्त्रिक्कबुद्धामा पवित्रं मङ्गलं परम् ईशानः प्राणदः प्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमः क्रमः अनुत्तमो दुराधर्षः कृतज्ञः कृतिरात्मवान् सुरेशः शरणं शर्म विश्वरेता प्रजाभवः अहत् संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वादरुच्युता वृषा कविरमेयात्मा सर्वयोगविनिश्रितः वसुर्वसुमनः सत्यः समात्मा संमितः समः अमोघः पुण्डरीकाक्षो विश्वकर्मा विशाकृतिः रुद्रो बहुशिरा वहपुर्विश्वयोनिः शुचिस्रवाः अमृतः शाश्वतस्थाणुर्वरारोः महातपा स्वर्गः सर्वविद्भानुर्विचक्षेणो जनार्दनः वेदो विद्विद्व्यङ्गो वेदाङ्गो विद्वित्कविः लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षः कृताकृतः चतुरात्मा चतुर्व्यूः चतुर्दृष्टा चतुर्भुजः भ्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्गदादिजः अनघो वियोजेता विश्वयोनिः पुनर्वसुः उपेन्द्रो वामनः प्रांशुरमोघा शुचिरुर्जितः अतीन्द्रः संग्रह सर्गो धृतात्मा नेमो यमः वेद्यो वैद्य सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देशवपुः श्रीमान् मे आत्मा महादधृक् महेश्वासो महीभर्ता श्रीनिवासः सतां गतिः अनिरुद्धासुरानन्दो गोविन्दो गोविदाम्पतिः मरीचिर्दमनो हंसः सुवर्णो भुजगोत्तमः हिरण्यनाभः सुतपा पद्मनाभः प्रजापतिः अमृतुः सर्वदिक्सिंहः सन्धाता सन्धिमा स्थिरः अजो दुर्मर्षणः शास्ता विशुद्धात्मा सुरार्यः गुरुर्गुरुत्तमो धाम सत्यः सत्यपराक्रमः निमिषो निमिषसहस्रग्भि वाचस्पतिरधारिधि अग्रणिर्ग्रामणिः श्रीमान् न्यायो नेता समीरणः सहस्रमूर्ता विश्वात्मा सहस्राक्षः सहस्रपात् आवर्तनो निवृत्तात्मा संवृतः संप्रमर्दनः अह संवर्तको वह्निरलो धरणीधरः प्रसादा प्रसन्नात्मा विश्वधिक् विश्वभिक् विभुः सत्कर्ता सत्कृतः साधुर्जह्नुर्नारायणो नरः असंख्येयो प्रमेयात्मा विशिष्टाशेषकिच्छुषिः सिद्धार्थः सिद्धिसङ्कल्पः सिद्धिदः सिद्धिसाधनः वृषाहि वृषभो विष्णुर्विश्वपरवा विशूदरः वर्धनो वर्धमानस्य विविक्तः श्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नैकरूपो विहद्रूपा सविभिष्टा प्रकाशनः ओजस्तेजो धुतिधरः प्रकाशात्मा प्रतापनः ऋद्धः स्पष्टाक्षरो मन्त्रश्चन्द्रान्दुभास्कराद्युतिः अमृतासुद्भवो भानुः ससबिन्दुः सुरेश्वरः औषधं जगतः सेतुः सत्यधर्मा पराक्रमः भूतभव्यभवन्नाथः पवनः पावनो नलः कामः कामकृत्कान्तः कामः कामप्रदः प्रभुः युगादिकृयुगावर्तो नेकमायु महासनः अदृश्यो व्यक्तरूपस्य सहस्रजितनन्तजेत् इष्टो विशिष्टः शिष्टेष्टः स्कन्धी नहसो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युतः प्रथितः प्राणदो वासुवानुजः अपां निधि निधिष्ठाता प्रमत्तः प्रतिष्ठितः
स्कंदः स्कंदधरो दुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुरादिदेवो पुरन्दरः अशोकस्तारणस्तारः शूरः सौरिर्जनेश्वरः अनुकूलसतावर्तः पद्मी पद्मनिभीक्षणः पद्मनाभोरविन्दाक्षः पद्मगर्भः शरीरभृत् महर्धिरिद्धो वृद्धात्मा महाक्षो गरुडध्वज अतुलः सर्वो भीमः समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः विक्षरो रोहितुर्मार्गो हेतुर्दामोदरः सः महीधरो महाभागो वेगवान् मितासनः उद्भवः शोभणा देवा श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहा व्यवस्यायो व्यवस्थाना संस्थानदः स्थानदो ध्रुवा परद्धि परमस्पष्टा स्पुष्टा पुष्टा सुभीक्षणा रामो विरामो विरजो मार्गो नेयो नयो नयः वीरः सत्यमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणा प्राणदः प्रणवः पृथुः हिरण्यगर्भः शत्रुघ्नो वाप्तो वायनथोक्षजः ऋतुः सुदर्शनः कालः परमेष्टि परिग्रहः उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारः स्थावरस्ताणुः प्रमाणं बीजमव्ययम् अर्थो नर्थो महाकोशो महाभोगो महाधनः अनिर्विष्णः स विष्णु भूर्धर्मयुपो महानखः नक्षत्रनेमिर्नक्षत्रे समः सामः समीहनः यज्ञयज्ञो महेजस्य क्रतुः सत्रां सतां गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमं सुब्रतः सुमुखः सूक्ष्मः सुघोषो सुखदा सुहृत् मनोहरो जिदक्रोधो वीरबाहुर्विदारणः स्वापनः स्वापसो वापे नैकात्मा नैककर्मकृत् वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वर धर्मगुप्त धर्मकिद्धर्मे सदसद क्षरमरैव च सदसरक्षरमक्षरम् अभिज्ञाता सहस्रांशुर्विदाता कृतलक्षणः गभस्तनेमिः सस्वस्था सिंहो भूतमहेश्वर आदिदेवो महादेवो देवेशो देवीभृद्गुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः शरीरभूतभृद्भोक्ता कवीन्द्रो भूरिदक्षिणः सोमपो मृतपः सोमः पुरजित् पुरुषोत्तमः विनियोजयः सत्यसन्धो दासारः शाश्वतां पतिः जीवो विनियता साक्षी मुकुन्दो मितविक्रमः अम्भो निन्धीनरन्तात्मा महोदधिशयोऽन्तकः अजो महारा स्वाभाव्यो जितामित्र प्रमूर्धनः आनन्दो नन्दनो नन्दा सत्यधर्मा त्रिविक्रमः महर्षि कपिलाचार्यः कृतज्ञो मेदनीपतिः त्रिपदस्त्रिदशाध्यक्षो महाशृङ्गः कृतानकृत् महावराहो गोविन्दः सुषेणः कनकाङ्गदी गुह्यो गभीरो गहनो गुप्तश्चक्रगदाधरः वेद्यास्वाङ्गो जितः कृष्णो दृढः सङ्कर्षणोच्युतः वर्णो वारणो वृक्षः पुषराक्षो महामनः भगवान् भगहानन्दे वनमाली हलायुधः आदित्यो ज्योतिरादित्या सहस्रेणुगतिसत्तमः सुन्धवाखण्डपरशुर्दारिणो तरुणप्रदः दिवस्पृक्सर्वदिव्यासो वाचस्पतिर्यो निजः त्रिसामा सामगः सामा निर्वाणां भेषसां विशाख संन्यासकृच्छमः शान्तो निष्ठा शान्तिः परायणां शुभांगा शान्तिदः सृष्टा कुमुदः कुवलेशयः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिवर्ति निवृत्तात्मा संसेव्ता सेवकिच्छिवः श्रीवत्सवक्षाः श्रीवासः श्रीपतिः श्रीमताम्बरः श्रीदः श्रीशः श्रीनिवासः श्रीनिधिः श्रीविभावनः श्रीधरः श्रीकरः श्रेयः श्रीमालोकत्रयाश्रयः
स्वच्छः स्वज्ञा सदानन्दो नन्दिर्ज्योतिर्गणेश्वर विधेतात्मा विधेयात्मा सदकृति छिन्न संशयः उदीर्णः सर्वचक्षुरनीशा शाश्वतस्थिरः भूषयो भूषणो भूतिर्भुशोको शोकनाशनः अर्चिस्मार्चितः कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रथिरता प्रद्युम्नो मिति विक्रमः कालनेमी निहावीरः सौरिः सूर्यजनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवा केशया हरिः कामदेवा कामपाला कामे कान्ताकृतागमः अनिदेशवपुर्विष्णुर्वीरो नन्तो धनञ्जयः ब्रह्मण्यो ब्रह्मकृद्ब्रह्म ब्रह्म ब्रह्म विवर्धनः ब्रह्मविद् ब्राह्मणो ब्रह्मे ब्रह्मज्ञो ब्राह्मणप्रियः महाकर्मो महाकर्मा महातेजा महोरगः महाक्रतुर्महायज्वा महायज्ञो महाहविः स्तव्यः स्तवप्रियः स्तोत्रां स्तुतिः स्तोतारणप्रियः पूर्णः पूर्यता पुण्यः पुण्यकृतिरनामयः मनोजवस्तीर्थकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेव वसुर्वसुमना हविः सद्गतिः सत्कृतिः सत्ता सद्भूतिः सत्परायणः सूरसेनो यदुश्रेष्ठः सन्निवासा सुयामुनः भूतावासो वासुदेवः सर्वासु निरयो नलः गर्भः गर्भदो दृप्तो दुर्धरोऽथापराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरप्यक्तः सतमूर्तिः सताननः एको नैकः स्तवः कः किं यत्तद्वदवनुत्तमं लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गचन्दनाङ्गदी वीरः विषमः शून्यो धृताशीरश्चलश्चलः अमानी मानदो मान्यो लोकस्वामी त्रिलोकधृत् सुमेधा मेधजो धन्या सप्तमेधाधराधरः तेजो वृषो धृतिधरा सर्वशस्त्रभिताम्बरः व्यग्रहो न्यग्रहो व्यग्रो नैकशृङ्गो गदाग्रजः चतुर्मूर्तिश्चतुर्बाहुश्चतुर्व्यूहुश्चतुर्गतिः चतुरात्मा चतुर्भावश्चतुर्वेदिविदेकपात् समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरार्यः शुभांगो लोकसारंगः सुतन्तुस्तन्तुवर्धनः इंद्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुन्दरः सुन्दो रत्ननाभः सुलोचनः अर्गो वाजसनः शृंगे जयन्ती सर्वविजयी सुवर्णबिन्दु रक्षोभ्यः सर्वभागेश्वरेश्वरः महाहृदो महागर्तो महाभूतो महानिधिः कुमुदः कुन्दरः कुन्दा प्रजन्यः पावनो नीलः अमृतासो मृतवपुः सर्वज्ञः सर्वतोमुखः सुलभः सुप्रतः सिद्धः शत्रुतापनः ग्रोधोदुम्बरो स्वस्चारुणानिसूदना सहस्रार्थे सप्तजिह्वा सप्तधा सप्तवाहना अमूर्तिरनघोचिन्तो भयकृत भयनाशना अरुण बृहत्कृशः स्थूलो गुणभिर्निगणो महान् अधृता स्वधृता स्वास्यः प्राङ्गवंशो वंशवर्धना भारभृत्कथितो योगे योगी सा सर्वकामदः आश्रमः श्रवणः सामा सुवर्णो वायुवाहना धनुर्धनो धनुर्वेदो दण्डो दमिता दमः अपराजिता सर्वसहो नियन्ता नेमो यमः सत्तवान् सात्विकः सत्या सत्यधर्मपरायणः अभिप्रियायः प्रियार्हुरः प्रियकृत प्रीतिवर्धना विहाय सद्गति ज्योतिः सुरुचिर्हुद्विद्विभु रविर्विरोचना सूर्या सविता रविलोचना अनंतो हुद्भोक्ता सुगतो नैकजोग्रजः अनिर्विष्णा सदा वर्षे लोकधिष्ठानमद्भुतः सनात्तमनः कपिला कविरप्ययः स्वस्थितः स्वस्थकृत् स्वस्ति स्वस्तिभुक् स्वस्ति दक्षिणः अरौद्रः कुण्डली चक्रे विक्रमयूर्जित शासनः सप्तातिका सप्तशः शिशिरः सर्वरीकरः अक्रूरः पेशलो दक्षो दक्षिणः समिताम्बरः वितत्तमो वीतभया पुण्यश्रवणकीर्तनः
उत्तारणो दुष्कृतः पुण्यो दुःस्वप्ननाशनः वीरः रक्षणः सन्तु जीवनः परिवस्थिता अनन्तरूपो अनन्तश्रीर्जिद्मन्युर्भयापः चतुरस्रो गभीरात्मा विदिशो व्यादिशो दिशः अनादिर्भूर्भुवो लक्ष्मीः सुवीरो रुचिराङ्गदः जननो जनजनमादिर्भीमो भीमपराक्रमः आधारनिलयो धाता पुष्पहास प्रजाकरः ऊर्ध्वः सत्पथाचार प्राणदः प्रणवः प्रणः प्रमाणं प्राणनिलयः प्राणभृत् प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्ममृत्युजरातिकः भूर्भुवः स्वस्तरुस्तार सविता प्रपितामह यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहन यज्ञभृद्यज्ञकृद्यज्ञी यज्ञभुग्यज्ञसाधना यज्ञान्तकृद्यज्ञयगुह्या मन्वन्नाद एव च आत्मयोनि स्वयं जातो वैखानः सामगायनः देवकी नंदनः स्रष्टा सिद्धि पापनाशना संगभृन्दकी चक्रे सारंग धनवा गदाधर रथांगपाणि रक्षोभ्य सरप्रहणायुधा ओं नमः इतीदं कीर्तनीयस्य केशवस्य महात्मना नाम्नां सहस्रं दिव्यानामशेषेण प्रकीर्तितां य इदं शृणुया नित्यं यश्चापि प्रकीर्तयेत् नाशुभं प्राप्नुयात् किञ्चित् सो मुन्निः च मानवः वेदांगो ब्राह्मणः स्यात् क्षत्रियो विजयी भवेत् वैश्यो धन समृद्ध्या सात् शूद्र सुखमो आप्नुयात् धर्मार्थी प्राप्नुयात् धर्म अर्थार्थी चात्रमो आप्नुयात् कामानमो आप्नुयात् कामी प्रजार्थी प्राप्नुयात् प्रजां भक्तिमान्यः सदोत्थाय श्रुतिस्तद्गतमानसः सहस्रं वासुदेवस्य नाम्नामेतत् प्रकीर्तयेत् यशः प्राप्नोति विपुलं ज्ञातिप्राध्यानमेव च अचलां श्रियं वाप्नोति श्रेयः प्राप्नोति मनुत्तमं न भयं क्वचिदाप्नोति वीर्यं तेजस्य विन्दति भवत्यरोगो द्युतिमान् बलरूपगुणान्वितः रोगार्तो मुच्यते रोगात् बद्धो मुच्येत् बन्धनात् भयान् मुच्येत् भीतस्तु मुच्येतापन्न आपदः दुर्गानदिरत्यासु पुरुषः पुरुषोत्तमम् स्तुवन्नाम सहस्रेण नित्यं भक्ति समन्वितः वासुदेवाश्रयो मर्त्यो वासुदेवपरायणः सर्वपापविशुद्धात्मा याति ब्रह्म सनातनं न वासुदेव भक्तानां न शुभं विजते क्वचित् जन्म मृत्यु जरा व्याधि भयं नैवोपजायते इवं स्तवमधीयाना श्रद्धा भक्त समन्वितः युज्येतात्मसुखशान्ति श्रीधृति स्मृति कीर्तिभिः न क्रोधो न च वात्सर्यं न लोभो न शुभामतिः भवन्ति कृतपुण्यानां भक्तानां पुरुषोत्तमे द्यौषचन्द्रार्कनक्षत्राखं दिशो भूर्महोदधिः वासुदेवस्य वीर्येण विवृतानि महात्मनः ससुरासुरगन्धर्वं सैरोकराक्षसं जगदवसेत वर्तेदं कृष्णस्य चराचरम् इंद्राणी मनोबुद्धि सत्त्वं तेजोबलं धृतिः वासुदेवात्मकन्याहु क्षेत्रज्ञं क्षेत्रज्ञ एव च सर्वागमानमाचार प्रथमं परिकल्पते आचार प्रभो धर्मो धर्मस्य प्रभुरच्युता ऋषयः पितरो देवा महाभूतानि धातवः जंगमा जंगमं चेदं जगन्नारायणोद्भवं योगो ज्ञानं तथा सांख्यं विद्या शिल्पादिकर्म च वेदाशास्त्राणि विज्ञानमेतत् सर्वं जनार्दनम् एको विष्णुर्महद्भूतं पृथग्भूतानेकैकशः स्त्रीलोकव्याप्तभूतात्मा भुङ्क्ते विश्वभुग्व्ययः इमं स्तवं भगवतो विष्णुर्व्यासेन कीर्तितं पठेद्य इच्छेत पुरुषा श्रेयः प्राप्तुं सुखानि च विश्वेश्वरमजं देवं जगतः प्रभराप्ययं भजयन्ते पुषराक्षं न ते यान्ति पराभवं यस्य स्मरणमात्रेण जन्मसंसारबन्धनात् विमुच्यते नमस्तस्मै विष्णवे
अनेकरूपरूपाय विष्णवे प्रहविष्णवे। वैशम्पायनुवाच श्रुत्वा धर्मान् शेषेण पावनानि च सर्वशः युधिष्ठिरः शान्तनवं पुनरेवाभ्यभाषत। युधिष्ठिरुवाच किमेकं दैवतं लोके किं वापेकं परायणं स्तुवन्ताकं कमर्चन्तः प्राप्नुयुर्मानवाः शुभं। को धर्मः सर्वधर्माणां भवतः परमो मतः किं जपन्मुच्यते जन्तुर्जन्म संसारबन्धनात्। भीष्म उवाच जगत्प्रभुं देवदेवमनन्तं पुरुषोत्तमं स्तुवन्नाम सहस्रेण पुरुषः सततोत्थितः तमेव चारयन् नित्यं भक्ता पुरुषमव्ययं ध्यायन् स्तुवन्नमश्च यजमानस्तमेव च। अनादिनिधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षं स्तवन् नित्यं सर्वदुःखातिगो भवेत्। ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतभवोद्भवम् एष मे सर्वधर्माणां धर्मोऽधिकतमो मतः। यद्भक्त्या पुण्डरीकाक्षं स्तवेत् चेन्नरः सदा परमं यो महत्तेजः परमं यो महत्तपः परमं यो महद्ब्रह्म परमं यः परायणं पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलं दैवतं देवतानां च भूतानां यो व्यः पिता यतः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिंश्च प्रलयं यान्ति पुनरेव युगक्षये तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोर्नाम सहस्रं मे शृणु पापभयापहम्। यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये। ॐ विश्वं विष्णुर्वषट्कारो भूतभव्यभवत्प्रभुः भूतकृत् भूतभृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमा गतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च। योगो योगविदां नेता प्रधानपुरुषेश्वरः नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः सर्वः सर्वास्यवस्थाणुर्भूतानिधिरिव्ययः सम्भवो भावनो भर्ता प्रभवः प्रभुरीश्वरः स्वयंभू शम्भुरादित्य पुषराक्षो महास्वनः अनाधिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो हृषीकेशः पद्मनाभोऽमरप्रभुः विश्वकर्मा मनुस्त्वष्टास्तविष्टः स्तविरुध्रुवः अग्राह्य शाश्वतः कृष्णो लोहिताक्षा प्रदर्दनः प्रभूतस्त्रिक्कबुद्धामा पवित्रं मङ्गलं परम् ईशानः प्राणदः प्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमः क्रमः अनुत्तमो दुराधर्षः कृतज्ञः कृतिरात्मवान् सुरेशः शरणं शर्म विश्वरेता प्रजाभवः अहत् संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वादरुच्युता वृषा कविरमेयात्मा सर्वयोगविनिश्रितः वसुर्वसुमनः सत्यः समात्मा संमितः समः अमोघः पुण्डरीकाक्षो विश्वकर्मा विशाकृतिः रुद्रो बहुशिरा वह्पुर्विश्वयोनिः शुचिस्रवाः अमृतः शाश्वतः स्थाणुर्वरारोः महातपा स्वर्गः सर्वविद्भानुर्विचक्षेणो जनार्दनः वेदो विद्विद्व्यङ्गो वेदाङ्गो वेदवित्कविः लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षः कृताकृतः चतुरात्मा चतुर्व्यूहुश्चतुर्दृष्टा चतुर्भुजः प्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः अनघो वियोजेता विश्वयोनिः पुनर्वसुः
उपेन्द्रो वामनः प्रांशुरमोघा शुचिरुर्जितः अतीन्द्रः संग्रह सर्गो धृतात्मा नेमो यमः वेद्यो वैद्य सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिदेशवपुः श्रीमान् मे आत्मा महादधृक् महेश्वासो महीभर्ता श्रीनिवासः सतां गतिः अनिरुद्धासुरानन्दो गोविन्दो गोविदाम्पतिः मरीचिर्दमनो हंसः सुवर्णो भुजगोत्तमः हिरण्यनाभः सुतपा पद्मनाभः प्रजापतिः अमृतुः सर्वदिक्सिंहः सन्धाता सन्धिमा स्थिरः अजो दुर्मर्षणः शास्ता विशुद्धात्मा सुरार्यः गुरुर्गुरुत्तमो धाम सत्यः सत्यपराक्रमः निमिषो निमिषसहस्रग्भि वाचस्पतिरधारधि अग्रणिर्ग्रामणिः श्रीमान् न्यायो नेता समीरणः सहस्रमूर्ता विश्वात्मा सहस्राक्षः सहस्रपात् आवर्तनो निवृत्तात्मा संवृतः संप्रमर्दनः अह संवर्तको वह्निरनिलो धरणीधरः प्रसादा प्रसन्नात्मा विश्वधिक् विश्वभिक् विभुः सत्कर्ता सत्कृतः साधुर्जह्नुर्नारायणो नरः असंख्येयो प्रमेयात्मा विशिष्टाशेषकिच्छुषिः सिद्धार्थः सिद्धिसंकल्पः सिद्धिदः सिद्धिसाधनः वृषाहि वृषभो विष्णुर्विश्वपरवा विशूदरः वर्धनो वर्धमानस्य विविक्तः श्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नैकरूपो विहद्रूपा सविभिष्टा प्रकाशनः ओजस्तेजो धुतिधरः प्रकाशात्मा प्रतापनः रिद्धः स्पष्टाक्षरो मन्त्रश्चन्द्रान्दुभास्कराद्युतिः अमृतासुद्भवो भानुः ससबिन्दुः सुरेश्वरः औषधं जगतः सेतुः सत्यधर्मा पराक्रमः भूतभव्यभवन्नाथः पवनः पावनो नलः कामः कामकृत्कान्तः कामः कामप्रदः प्रभुः युगादिकृयुगावर्तो नेकमायु महासनः अदृश्यो व्यक्तरूपस्य सहस्रजितनन्तजेत् इष्टो विशिष्टः श्रेष्ठेष्टः स्कन्धी नहसो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युतः प्रथितः प्राणदो वासुवानुजः अपां निधिष्ठाता प्रमत्तः प्रतिष्ठितः स्कन्दः स्कन्दधरो दुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुरादिदेवो पुरन्दरः अशोकस्तारणस्तारः शूरः सौरिर्जनेश्वरः अनुकूला सतावर्तः पद्मी पद्मनिभीक्षणः पद्मनाभोरविन्दाक्षः पद्मगर्भः शरीरभृत् महरद्धिरिद्धो वृद्धात्मा महाक्षो गरुडध्वज अतुलः सर्वो भीमः समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः विक्षरो रोहितुर्मार्गो हेतुर्दामोदरः सः महीधरो महाभागो वेगवान् मितासनः उद्भवः शोभणा देवा श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहा व्यवस्यायो व्यवस्थाना संस्थानदः स्थानदो ध्रुवा परद्धि परमस्पष्टा स्पुष्टा पुष्टा सुभीक्षणा रामो विरामो विरजो मार्गो नेयो नयो नयः वीरः सत्यमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणा प्राणदः प्रणवः पृथुः हिरण्यगर्भः शत्रुघ्नो वाप्तो वायुरथोक्षजः ऋतुः सुदर्शनः कालः परमेष्टि परिग्रहः उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारः स्थावरस्ताणुः प्रमाणं बीजमव्ययम् अर्थो नर्थो महाकोशो महाभोगो महाधनः अनिर्विष्णः स विष्णु भूर्धर्मयुपो महानखः
नक्षत्र नेमिर्नक्षत्रे समः सामः समीहनः यज्ञ यज्ञो महेजस्य क्रतुः सत्रां सतां गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमं सुब्रतः सुमुखः सूक्ष्म सुघोषो सुखदा सुहृत् मनोहरो जिदक्रोधो वीरबाहुर्विदारणः स्वापनः स्वापसो वापे नैकात्मा नैककर्मकृत् वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वर धर्मगुप्त धर्मकिद्धर्मे सदसद क्षरमरैव च सदसरक्षरमक्षरम् अभिज्ञाता सहस्रांशुर्विदाता कृतलक्षणः गभस्तनेमिः सस्वस्था सिंहो भूतमहेश्वर आदिदेवो महादेवो देवेशो देवीभृद्गुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः शरीरभूतभृद्भोक्ता कवीन्द्रो भूरिदक्षिणः सोमपो मृतपः सोमः पुरजित् पुरुषोत्तमः विनियोजयः सत्यसन्धो दासारः शाश्वतां पतिः जीवो विनियता साक्षी मुकुन्दो मितविक्रमः अम्भो निन्धीनरन्तात्मा महोदधिशयोऽन्तकः अजो महारा स्वाभाव्यो जितामित्र प्रमूर्धनः आनन्दो नन्दनो नन्दा सत्यधर्मा त्रिविक्रमः महर्षि कपिलाचार्यः कृतज्ञो मेदनीपतिः त्रिपदस्त्रिदशाध्यक्षो महाशृङ्गः कृतानकृत् महावराहो गोविन्दः सुषेणः कनकाङ्गदी गुह्यो गभीरो गहनो गुप्तश्चक्रगदाधरः वेद्यास्वाङ्गो जितः कृष्णो दृढः सङ्कर्षणोच्युतः वर्णो वारणो वृक्षः पुषराक्षो महामनः भगवान् भगहानन्दे वनमाली हलायुधः आदित्यो ज्योतिरादित्या सहस्रेण गतिसत्तमः सुन्धवाखण्डपरशुर्दारिणो तरुणप्रदः दिवस्पृक् सर्वदिव्यासो वाचस्पतयो निजः त्रिसामा सामगः सामा निर्वाणां भेषसां विशाख संन्यासकृच्छमः शान्तो निष्ठा शान्तिः परायणां शुभांगा शान्तिदः सृष्टा कुमुदः कुवलीशयः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिवर्ति निवृत्तात्मा संसेव्ता सेवकिच्छिवः श्रीवत्सवक्षाः श्रीवासः श्रीपतिः श्रीमताम्बरः श्रीदः श्रीशः श्रीनिवासः श्रीनिधिः श्रीविभावनः श्रीधरः श्रीकरः श्रेयः श्रीमालोकत्रयाश्रयः स्वक्षः स्वज्ञा सदानन्दो नन्दिर्ज्योतिर्गणेश्वर विजेतात्मा विधेयात्मा सदकृति छिन्न संशयः उदीर्णः सर्वचक्षुरनीशा शाश्वतस्थिरः भूषयो भूषणो भूतिर्भुशोको शोकनाशनः अर्चिस्मार्चितः कुम्भो विशुद्धात्मा विशूधरः अनिरुद्धो प्रथिरता प्रद्युम्नो मितिविक्रमः कालनेमी निहावीरः सौरिः सूर्यजनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवा केशया हरिः कामदेवा कामपाला कामे कान्ताकृतागमः अनिदेशवपुर्विष्णुर्वीरो नन्तो धनञ्जयः ब्रह्मण्यो ब्रह्मकृद्ब्रह्मा ब्रह्म ब्रह्म विवर्धनः ब्रह्मविद् ब्राह्मणो ब्रह्मे ब्रह्मज्ञो ब्राह्मणप्रियः महाकर्मो महाकर्मा महातेजा महोरगः महाक्रतुर्महायज्वा महायज्ञो महाहविः स्तव्यः स्तवप्रियः स्तोत्रां स्तुतिः स्तोतारणप्रियः पूर्णः पूर्यता पुण्यः पुण्यकृतिरनामयः मनोजवस्तीर्थकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेव वसुर्वसुमना हविः सद्गतिः सत्कृतिः सत्ता सद्भूतिः सत्परायणः सूरसेनो यदुश्रेष्ठः सन्निवासा सुयामुनः भूतावासो वासुदेवः सर्वासु निलयो नलः दर्भः दर्वदो दृप्तो दुर्धरोथा पराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरप्यक्तः शतमूर्तिः शताननः एको नैकः स्तवः कः किं यत्तद्वद्वनुत्तमम्
लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमांगो वरांगचंदनांगदी वीरः विषमः शून्यो धृताशीरश्चलश्चलः अमानी मानदो मान्यो लोकस्वामी त्रिलोकधृत् सुमेधा मेधजो धन्या सप्तमेधाधराधरः तेजो वृषो धृतिधरा सर्वशस्त्रभिताम्बरः व्यग्रहो न्यग्रहो व्यग्रो नैकशृङ्गो गदाग्रजः चतुर्मूर्तिश्चतुर्बाहुश्चतुर्व्यूहुश्चतुर्गतिः चतुरात्मा चतुर्भावश्चतुर्वेदिविदेकपात् समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरार्यः शुभांगो लोकसारंगः सुतन्तुस्तन्तुवर्धनः इंद्रकर्मा महाकर्मा कृतकर्मा कृताकमः उद्भवः सुंदरः सुन्दो रत्ननाभः सुलोचनः अर्गो वाजसनः श्रृंगे जयन्ती सर्वविजयी सुवर्णबिन्दु रक्षोभ्यः सर्वभागेश्वरेश्वरः महाहृदो महागर्तो महाभूतो महानिधिः कुमुदः कुन्दरः कुन्दा प्रजन्यः पावनो नीलः अमृतासो मृतवपुः सर्वज्ञः सर्वतोमुखः सुलभः सुप्रतः सिद्धः शत्रुतापनः ग्रोधोदुम्बरो स्वस्चारुणानिसूदना सहस्रार्थे सप्तजिह्वा सप्तधा सप्तवाहना अमूर्तिरनघोचिन्तो भयकृत भयनाशना अरुण बृहत्कृशः स्थूलो गुणभिर्निगणो महान् अधृता स्वधृता स्वास्यः प्राङ्गवंशो वंशवर्धना भारभृत्कथितो योगे योगी सा सर्वकामदः आश्रमः श्रवणः सामा सुवर्णो वायुवाहना धनुर्धनो धनुर्वेदो दण्डो दमिता दमः अपराजिता सर्वसहो नियन्ता नेमो यमः सत्तवान् सात्विकः सत्या सत्यधर्मपरायणः अभिप्रियायः प्रियार्हुरः प्रियकृत प्रीतिवर्धना विहाय सद्गति ज्योतिः सुरुचिर्हुद्विद्विभु रविर्विरोचना सूर्या सविता रविलोचना अनंतो हुद्भोक्ता सुगतो नैगजोग्रजः अनिर्विष्णा सदामर्षे लोकधिष्ठानमद्भुतः सनात्तमनः कपिला कविरप्ययः स्वस्थितः स्वस्थकृत् स्वस्ति स्वस्तिभुक् स्वस्ति दक्षिणः अरौद्रः कुण्डली चक्रे विक्रमयूर्जितस्य शासनः सप्तातिका सप्तशः शिशिरः सर्वरीकरः अक्रूरः पेशलो दक्षो दक्षिणः समिताम्बरः वितत्तमो वीतभया पुण्यश्रवणकीर्तनः उत्तारणो दुष्कृतः पुण्यो दुःस्वप्ननाशनः वीरः रक्षणः सन्तु जीवनः परिवस्थिता अनन्तरूपो अनन्तश्रीर्जितमन्युर्भयापः चतुरस्रो गभीरात्मा विदिशो व्यादिशो दिशः अनादिर्भूर्भुवो लक्ष्मीः सुवीरो रुचिराङ्गदः जननो जनजनमादिर्भीमो भीमपराक्रमः आधारनिलयो धाता पुष्पहासः प्रजाकरः ऊर्ध्वः सत्पथाचारः प्राणदः प्रणवः प्रणः प्रमाणं प्राणनिलयः प्राणभृत् प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्ममृत्युजरातिकः भूर्भुवः स्वस्तरुस्तारा सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहना यज्ञभृद्यज्ञकृद्यज्ञी यज्ञभुग्यज्ञसाधना यज्ञान्तकृद्यज्ञयगुह्या मन्वन्नाद एव च आत्मयोनि स्वयं जातो वैखानः सामगायनः देवकी नन्दनः स्रष्टा सितिसः पापनाशना संगभृन्दकी चक्रे सारंगधनवा गदाधरा रथांगपाणि रक्षोभ्य सरप्रहणायुधा ओं नमः इति